మైత్రావర్ణో అనుజానాదు తస్మై విరూపాక్షాయ దంతాన్
समुद्राय विश्वजसे सुधाय विश्ववेदसे स्वाध्याय प्रजेदसे सहस्राध्याय ब्रह्मसूत्राय परमात्मगौतमाय नमः। ॐ तमस्तदे कृष्णश्च दश सत्यं च क्रोधश्च त्यागश्च दृश्य धर्मश्च सत्त्वं च वाच मनश्च आत्मा च ब्रह्म च तानि प्रभजे तानि मामवन्तु। Thank you.
तमेवं विद्वान् अमृतैवं भवति नान्यपन्थाय नाय विद्यते सत्यमसी वशिष्ठा
Yeah.
Yeah.
Thank you.
Thank you.
Krishna, Krishna.
Thank you.
Aquí no tengo. Aquí no tengo.